हरि ओम नमो नमः सर्वेभ्यः। अस्माभिः एतावता यणसन्धि, अयादिसन्धि, गुणसन्धि तथा अधुना वृद्धिसन्धिप्रकारं वयं पठन्तः स्मः। तत्र वृद्धिरेचि इति वृद्धिविधायकम् एकं सूत्रं दृष्टं। ततः अधुना अपरं सूत्रम् एतेधत्युत्सु एतं पठिष्यामः। अहं स्लैड् शेर् करोमि। दृश्यते खलु? आम्। अधुना सूत्रम् एवम् अस्ति। एतेधत्युत्सु इति सूत्रम्। एतेधत्युत्सु तस्य सूत्रार्थम् एवम् अस्ति। अवर्णात् एजाद्योः एति एधत्योः उठि च परे वृद्धिरेकादेशः स्यात्। अधुना मया पूर्वम् उक्तं कथं सूत्रम् अवगन्तव्यं। सूत्रे किं किं द्रष्टव्यं? तत्र सर्वप्रथमं पञ्चम्यन्तपदम् अस्ति चेत् तत् पूर्वनिमित्तं वर्तते। यदि सूत्रे एव सप्तमी विभक्त्यर्थं किमपि पदम् आयाति तन्निमित्तं भवति परनिमित्तं। यः आदेश इत्यादिकं कर्तव्यं सः सर्वदा प्रथमा विभक्तौ भवति इति अर्थः। सूत्रे एति, एधति तथा उत्सु इति बहुवचनान्तरूपं। जगत्सु यथा भवति तथैव उत्सु। एति एधति उत्सु इति त्रयशब्दाः बहुवचनान्त तेषां रूपं भवति एतेधत्युत्सु सप्तमी विभक्त्यन्तपदम्। एते निमित्तं चेत् पूर्वनिमित्तं किम्? अनुवृत्त्या अवर्णात् इति पदं स्वीक्रियते। अवर्णात् अवर्णात् इति परनिमित्तम् अस्ति, पूर्वनिमित्तं वर्तते। पूर्वस्मिन् पदे किं स्यात् इति चेत् अवर्णः स्यात्। तस्य पर किं स्यात् उच्यते। ऐदर् एति एधति द्विवचनं क्रियते। एति एधत्योः मध्ये मया एकं पदं त्यक्तं। पूर्वम् एतद् अवगच्छन्तु। एति एधति। एति इति इण्गतौ धातोः वर्तमानकालस्य लट्लकारस्य प्रथमपुरुषस्य एकवचनं भवति। तथैव एधति इति एधृ धातोः लट्लकारस्य वर्तमानकालस्य प्रथमपुरुषस्य एकवचनं खलु? अधुना सूत्रे तु साक्षात् एति एधत्योः इति नामवत् डिक्लैन् कृतं। हरि सप्तमी विभक्ति डुअल् भवति। एति एधत्योः हरियोः, हरियोः एति एधत्योः तथा अस्ति सप्तमी डुअल्। किन्तु अधुना किम् उक्तं? पुनः एति एधत्योः इति सप्तमी डुअल्। तेषां विशेषणम् एकं तैः योजितम्। एजाद्योः। एति एधत्योः धातुः तु स्यात्, किन्तु सः कीदृशः स्यात्? तस्य आदौ किं स्यात्? एच् स्यात्। एच् नाम किम्? ऐदर् ए और ओ तस्य आदौ स्यात् इति अर्थः खलु? अधुना किमर्थं तत् योजितं तस्य अर्थमपि वयं पश्यामः अनन्तरम्। एतत् एकं निमित्तं खलु? अन्यद् निमित्तम् अस्ति ऊठि। ऊठि इति एकं निमित्तं। यदि तादृशी अवस्था अस्ति चेत् पूर्वपरयोः स्थाने एकः वृद्धिरेकादेशः स्यात् इति सूत्रार्थः। अधुना यदि सूत्रार्थः अवगतः चेत् उदाहरणं प्रति गच्छामः। उदाहरणेन इतोपि सूत्रार्थं स्पष्टीकरोमि। प्रथमम् उदाहरणम् अस्ति उप प्लस एति। सर्वप्रथमम् अत्र किं सूत्रम् आगमिष्यति?
सामान्यसूत्रं नाम उत्सर्गसूत्रं यद्यद् वर्तते तत् आनेतव्यम्। किं भवेत् सर्वप्रथमं, किं प्राप्येत? प्लस ए will make a guna. गुणादेशः प्राप्नोति। केन सूत्रेण? गुणादेश। हाँ, किन्तु सूत्रं आदौ वक्तुं गुणः केन? वदन्तु। आदौ गुणः आद्गुणः। आद्गुणः हाँ, आद्गुणः इति सूत्रेण किं भवति? गुणादेशः अवर्णः प्राप्नोति। गुणः प्राप्ते सति गुणादेशस्य निषेधार्थम् एकं सूत्रम् आयाति। किं तत् सूत्रम्? गुणादेशस्य अपि वृद्धि। हाँ, तस्य सूत्रं किं? वृद्धिविधायकं सूत्रं वक्तव्यम्। वृद्धिरेचि। हाँ, वृद्धिरेचि इति सूत्रम् अधुना अत्र प्राप्नोति। वृद्धिरेचि किं वदति? अवर्णात् एचि परे सति वृद्धिरेकादेशः स्यात्। वृद्धिः एकादेशः स्यात्। अस्तु, वृद्धिः अत्र प्राप्नोति। वृद्धेः अपि अपवादसूत्रं मया उक्तं। किम् आसीत् तत्? इङ्गिपररूपम्। इङ्गिपररूपम्। इङ्गिपररूपं सूत्रं किं वदति? यदि पर्टिकुलर्ली देर् इस् अ प्रिफिक्स which ends with a, like upa, which is ending with a, akaranta upasargah tatra vartate, tasya pare paranimittam kim syat? engi. एङ्गादौ धातौ स्यात्। अधुना धातु अस्ति एङ्गतौ एति धातु वर्तते, तत्र तस्य आदौ एकारः अस्ति। एकारः अस्ति इति कृत्वा तत्र पररूपं प्राप्नोति। अधुना पररूपस्य अपि अपवादात्मकम् इदं सूत्रं। किम्? एतेदत्युत्सु किं वदति एतत् सूत्रम्? अवर्णात् अवर्णान्त कश्चन शब्दः वर्तते, उप इति शब्दः अस्ति, पदम् अस्ति। अस्तु, ततः किं परे स्यात्? पर्टिकुलर्ली दे आर सेइंग अबाउट इङ्गतौ धातौ which has ejadi. So now eti is ingatau dhatu and which starts with a. So particularly they are directly saying dhatus. In engi pararupam they say any dhatu which starts with a or o. Here they are particularly referring only ingatau dhatu which starts with a, or only a the dhatu which starts with h. Right? So now again this is becoming apavada or pararupa. Did you get the meaning of this sutra? Okay, one part of this sutra we have seen. Now upa plus eti. Purva nimittam is akara, para nimittam is eti, ejadi, ingatau dhatu. So a. So both are going to change into vriddhihi. Now a plus a, vriddhi would happen. I, sthanyantaratamaha we need to use again. It will change into upaite, upaiti, right? It becomes upaiti. It means samipe gamanam, pass jana, going near. Aham bhagavantam upaimi इति उत्तमपुरुषस्य एकवचनं भविष्यति। सः अथवा भक्तः भगवन्तम् उपैति। एतत् अवगतम्? अधुना अग्रिमम्। उप प्लस एधते। अत्रापि तथैव प्रक्रिया। किं भविष्यति? उप इति अवर्णान्त शब्दः अथवा पदं, तस्मात् अनन्तरं कः शब्दः, कः धातुः तत्र वर्तते इति चेत् एद् इति धातु, तस्य वर्तमानकालस्य एधते इति रूपं वर्तते। अधुना पुनः इदं सूत्रं पररूपसूत्रस्य अपवादं करोति। वृद्धिरेचि इत्यस्य अपि अपवादं पररूपम् इति आसीत्,
पररूपस्य अपवादात्मकम् इदं सूत्रम् अनेन वृद्धिः आदेशः भवति इति चेत् उपैधते समाना प्रक्रिया अत्रापि उपैधते। अधुना किं किं दृष्टम् अस्माभिः? सूत्रस्य अवर्णात् एजाद्योः एति एधत्योः एवं पाठ एवं भागं वयं पठितवन्तः। अधुना अवर्णात् उठि च परे, अवर्णात् उठि च परे एतत् प्रति आगच्छामः। तत्र एकः शब्दः वर्तते पृष्ठवाट् नाम वृषभः इति तस्य अर्थः भवति। तस्य यदि षष्ठ्यन्तरूपं साधनीयं भवति, षष्ठी एकवचनं, तदा तत्र प्रक्रिया बह्वी प्रक्रिया वर्तते। तत् सुबन्तप्रकरणे वयं पठिष्यामः। अत्र साक्षात् उदाहरणं प्रति आगच्छामि। तत्र किं पृष्ठवाट् इति शब्दः, तस्य पृष्ठ प्लस तत्र उट् इति आगमः भवति। उट् ततः अत्र पृष्ठवाः इति पदमासीत्। तत्र दर्शयामि वा प्रक्रियाम्? अस्तु, प्रक्रियायाः अत्र अवकाशः न स्यात्, साक्षात् सन्धिं प्रति एव गच्छामः। पृष्ठ अधिक ऊहः इति तत्र पदद्वयं। पृष्ठ इति अकारान्त शब्दः, ऊहः इति ऊठ् सम्बन्धी ऊहः वर्तते, ऊ वर्तते। तत्र वस्तुतः कः आदेशः प्राप्येत? किं सूत्रं प्राप्येत तत्र? R plus O next O. ओ गुणादेश should happen, right? Oh, it's आद्गुणः should right, happen. right. आद्गुणः प्राप्नोति, तत् प्राप्ते सति इदं सूत्रम् एत्तेधत्युट्सु इति तस्य अपवादं करोति। अत्र इङ्गिपररूपम् इत्यस्य अवकाशः एव नास्ति चेत् इङ्गिरूपम् इङ्गिपररूपम् इति सूत्रम् अत्र न आनेतव्यं। तत्र किमर्थं न आनेतव्यं? प्रथमतः तत्र उपसर्ग एव नास्ति। द्वितीयं तत्र धातुः तु धातुरूपं नास्ति ऊह इति चेत् इङ्गिपररूपम् अत्र न आगमिष्यति। अस्तु, चेत् साक्षात् आद्गुणः प्राप्तम्, आद्गुणप्राप्ते सति एत्तेधत्युट्सु इति सूत्रं तस्य अपवादं करोति। तस्मात् वस्तुतः तैः स्पष्टतया उक्तं, यदि अकारान्त कश्चन शब्दः वर्तते, यथा अहम् एतत् दर्शयामि, यदि अकारान्त कश्चन शब्दः वर्तते, तस्य अनन्तरं यदि ऊठ् सम्बन्धी शब्दः वर्तते, अत्र ऊ इति ऊठ् आगमः वर्तते तस्य धातु तस्य पृष्ठवाट् इति रूपसाधनार्थं। तेन पृष्ठ प्लस ऊहः इति स्थिति। अधुना अकारस्य स्थाने तथा ऊकारस्य स्थाने औ इति वृद्धिरेकादेशः भवति। तेन पृष्ठौहः इति रूपं साध्यते। पृष्ठौहः इत्यस्य अर्थः वृषभस्य इति षष्ठ्यन्त फॉर्म। तस्य प्रथमाविभक्ति एकवचनं भवति पृष्ठवाट्। तत्र लघुसिद्धान्तकौमुद्यां पश्यामः, तस्य अर्थः दत्तः वर्तते। भवतां सकाशे यदि पुस्तकम् अस्ति चेत् निश्चयेन टिप्पणी इत्यादिकं पश्यन्तः भवन्तु। गमनकाले स्कन्दरोपितकाष्ठवाहको वत्सः, पृष्ठवाट् इति उच्यते। सः यः किं भारं वहति खलु, सः वृषभः अथवा तस्य वत्सः पृष्ठवाट् इति नाम्ना ज्ञायते। अस्तु, अधुना किं किं पठितम्? उपैति, उपैधते, पृष्ठो, पृष्ठौः। अधुना एका शङ्का वर्तते। शङ्का किम् आसीत्? भवन्तः केवलम् एवं सूत्रं वदन्तु। किं सूत्रम्? अवर्णात् एति एदत्योः उठि च परे वृद्धिरेकादेशः स्यात्, एवमेव वक्तव्यं। किमर्थम् एजाद्योः इति पदं तत्र आनीतम् इति शङ्का।
शंका अवगता, यदि शंका अवगता स्यात् तर्हि सूत्रार्थं तस्य समाधानम् अवगम्यते. They are saying, why unnecessarily you are adding the pada ejadyoho? Just use eti, right? No need to use three more words. And there is a famous व्याकरण. एकमात्रा लाघवेन पुत्रोत्सवं मन्यन्ते वैयाकरणिकाः. If they could remove one matra, they get the joy of getting new baby, right? पुत्रोत्सव मन्यन्ते वैयाकरणिकाः. तो यहाँ तो देख जाएगा ज अ, बहुत सारी मात्राएं यहाँ जाने वाली हैं, तो कितना आनंद हो. तो अननेसेसरी पद आपने यूज नहीं करने चाहिए, ऐसा पूर्व पक्ष वहाँ है. तो एजात्यो इति सूत्रे किमर्थं स्थापितं, तस्य किमपि प्रयोजनम् अस्ति वा, अथवा एति एधत्योः इति पर्याप्तं नास्ति वा इति तेषां शंका. तस्य समाधानम् एवं वर्तते. वस्तुतः एति इति इणगतौ धातौ तस्य एकवचनं तैः तु दत्तम्. एति इति शब्देन इणगतौ धातुः स्वीक्रियते. वस्तुतः इणगतौ धातुं यदि चालयामः तस्य रूपाणि कथं भवन्ति? एति, इतः, यन्ति, एषि, इतः, इथ, एमि, इव, इमः. एवम्. अधुना तत्रापि एतानि सर्वाणि रूपाणि भवन्ति खलु. तत्र यदि एजादि इति पदं सूत्रे न उपयुज्यते चेत् इतः इति रूपम् अस्ति खलु द्विवचनान्तं, तत्रापि वृद्धिः प्राप्येत. तेन अनिष्टरूपं भवति. अनिष्टरूपं वयं न इच्छामः इति कृत्वा तैः एजादि इति रूपं तत्र स्थापितं. यदि एच् नाम एजादि इति पदं सूत्रे न स्थापितं चेत् किं भविष्यति? अनिष्टरूपं भविष्यति. उपैतः इति अनिष्टं रूपं. तथा वयं शास्त्रे न पश्यामः. इतः अतः तैः एजादि इति स्थापितं. एच् इति कथनेन ए तथा ओ स्वीक्रियते. अत्र इतः इत्यस्मिन् पदे आदौ एकारः अपि नास्ति, ओकारः अपि नास्ति इति कृत्वा तत्र किं न भविष्यति? वृद्धिः न भविष्यति इति अर्थः. कुत्र? यदि इण्गतौ इतः इति अपि इण्गतौ धातु, किन्तु तस्य आदौ एजादि नास्ति. यत्र यत्र एजादित्वं नास्ति, एच्त्वं नास्ति, तत्र तत्र वृद्धिः न भवेत् इति अर्थः. एतत् स्पष्टं वा? वृद्धिः न भविष्यति चेत् सामान्यसूत्रं यद् उत्सर्गसूत्रं वर्तते आद्गुणः, तेन सूत्रेण साक्षात् गुणादेशः इति तस्य अर्थः. तथैव मा भवान् प्र प्लस इदिधत्. वस्तुतः एध धातोः इदं रूपं, किन्तु तत्रापि एच्त्वं नास्ति, एकारः अपि नास्ति, ओकारः अपि नास्ति इति कृत्वा अत्रापि वृद्धिरेकादेशः न प्राप्नोति इति अर्थः. यदि एजाद्योः इति पदं सूत्रे न स्थाप्यते, अत्र प्रैदिधत् इति अनिष्टं रूपं भविष्यति. प्रैदिधत् तत्तु अस्माभिः न इष्यते इति कृत्वा तत्रापि गुणादेशः विधातव्यः, गुणादेशः कर्तव्यः इति तस्य अर्थः. अत्र यदि शंकाः सन्ति चेत् पृच्छन्ति. स्पष्टम्? अरे वाह, चलो अग्रे. अधुना एतस्मिन्नेव सूत्रे कानिचन वार्तिकानि तत्र भविष्यन्ति. 4 वार्तिकानि तत्र आगमिष्यन्ति. तत्र प्रथमम् अस्ति अक्षादुहिन्यामुपसङ्ख्यानम् इति प्रथमं वार्तिकं. तस्य अर्थः अपि भवन्तः कर्तुं शक्नुवन्ति. कथम्? अक्ष इति कश्चन शब्दः. अक्षात् इति पञ्चम्यन्त फॉर्म्. उहिन्याम्, उहिनि इति शब्दः, तस्य सप्तम्यन्त इदं रूपं वर्तते. सप्तम्यन्तम् इदं रूपम् उहिन्याम् इति, उपसङ्ख्यानम् इति एकवचनम्.
अक्षात् नाम अक्षशब्दात् इति तस्य अर्थः। अक्षशब्दात् ऊहिणी शब्दे परे सति नाम किम्? ऊहिन्यां यदि ऊहिणी शब्दं चालयामः, नदी शब्दं चालयामः, सप्तमी एकवचनं किं भवति? नद्यां, खलु? नद्यां। तथैव ऊहिन्याम् इति साक्षात् वार्तिकेतैः उपयुक्तं। मया वार्तिकार्थः एवं कृतः, ऊहिनी शब्दे परे सति। ऊहिनी शब्दे परे सति। अयं वार्तिकार्थः तत्र लघुसिद्धान्तकौमुद्यां न दत्तः, साक्षात् सूत्रार्थम् अवगत्य मया एवम् अर्थः कृतः। किम्? ऊहिनी शब्दे परे सति किं भवति? पूर्वपरयोः स्थाने वृद्धिरेकादेशः वक्तव्यः। उपसंख्यानमिति शब्दस्य अर्थः एवं वक्तव्यम्, एवं ऐड् कर्तव्यम् इति अर्थः भवति। अस्तु चेत् साक्षात् अत्र गच्छामः। अक्ष इति शब्दः, तस्य परे ऊहिनी इति शब्दः वर्तते। वस्तुतः तत्र कः आदेशः प्राप्येत? सामान्यसूत्रं किम्? Sutra for Vidhi, isn't it, sir? न, वृद्धिः न भविष्यति अत्र। कस्मात्? वृद्धि इत्यस्य कृते निमित्तं किम्? एचि। Okay, this is A plus U. Okay. You cannot apply even ette dhatyutsu. Why? Because there is a aksha shabda and there should be either eti, either edhati or uthi. There is no eti, no edhati, and not uthi. This is special shabda uhini. So that's why even you cannot apply ette dhatyutsu. But there is a form akshauhini we find in any textbook like in Gita, etc., Mahabharata, akshauhini iti shabda. So now what to do? Even Panini might have forgot to mention this. So that's how Vartikara comes, and whatever is anukta, he brings and he explains. You should apply even uhini shabda in that previous sutra. Means what? If there is a aksha shabda followed by uhini shabda, there you have to do vriddhi rekadesha. That's how he is suggesting. Then what happens? Aksha plus uhini gunadesha prapte sati anena vartikena वृद्धि रेखादेशः भवति। तेन अक्षौहिणी इति रूपं साध्यते। अधुना अक्षौहिणी इत्यस्मिन् पदे पश्यन्तु, अक्षौहिणी, एक अक्षौहिणी सेनायां कति सैनिकाः, कति अश्वाः इत्यादिकं भवन्ति, तस्य विस्तारः लघुसिद्धान्तकौमुद्यां दत्तं वर्तते। रथाः कति? 21,870 इति रथाः। तथैव गजाः। तथा अश्वाः कति इति चेत् 65,650। तथा एतेषां सैनिकानां संख्या पश्यन्तु। एते सर्वे मिलित्वा एक अक्षौहिणी सेना भवति। महाभारते कति संख्या भविष्यति भवन्तः चिन्तयन्तु अधुना। गणिते अहं तथा किं प्रवीणः नास्मि, किन्तु भवन्तः ऊहितुम् अत्र शक्नुवन्ति कति जनाः तत्र गताः, एवम् अश्वाः, गजाः, कति रथाः इत्यादिकं सर्वम्। अस्तु, अक्षौहिणी इति रूपमपि साधितम्। अग्रिमं वार्तिकं प्रति गच्छामः। अग्रिमं वार्तिकम् अस्ति प्राद् ऊह ऊढ ऊढि एष एष्येषु। तैः साक्षात् संधि इत्यादिकं कृत्वा रूपाणि दत्तम्। अत्र मया किञ्चित् मध्ये मध्ये डैश कृत्वा स्थापितम्। अत्रापि भवन्तः अर्थं कर्तुं शक्नुवन्ति। प्रात् इति प्र उपसर्गस्य पंचमी विभक्ति एकवचनं रूपं। नाम किम्? अस्माभिः किं प्राप्तं?
पूर्वनिमित्तं प्राप्तं। प्र उपसर्गात् यदि केचन शब्दाः परे विद्यन्ते, परनिमित्तं किम्? ऐदर् देर् शुड् बि ऊह, ऊठ, ऊठि, एष प्लस एष्य। एते शब्दाः यदि परे विद्यन्ते, कस्य परे? प्र उपसर्गस्य परे, चेत् किं भवति? तत्रापि वृद्धिरेकादेशो वक्तव्यः इति तस्य अर्थः। अवगतं? सरलमस्ति। प्र इत्यस्मात् शब्दात् यदि ऊहः इति शब्दः वर्तते, तत्र किं? वृद्धिरेकादेशः कर्तव्यः। आद्गुणः प्राप्नोति, तं प्रबाद्य अनेन वार्तिकेन वृद्धिरेकादेशः भवति इति तस्य अर्थः। प्र प्लस ऊहः, इट बिकम्स प्रऊहः। उत्तमः तार्किकः इति तत्र भवन्तः, मया तु हिंदी भाषया लिखितम्, अथवा उत्तमः तार्किकः इति संस्कृते तत्र भविष्यति। प्रऊहः, ऊहापोह विचार इति विवेक चूडामणौ अयं शब्दः उपयुज्यते। ऊह नाम तर्क करणीयम्। Next, same, if there is a upasarga ending with like pra, particularly pra upasarga, followed by utha shabda, there should be vriddhi rekadeshah, again praudha iti shub. Tasya arthah paripakvah, mature person or mature someone, right? Similarly, pra plus udhi iti shabdah, तस्य प्रौढता इति अर्थः। प्रौढी आपल्याकडे म्हणतात ना, प्रौढी मिरवणे, शेखी मिरवणे, त्या अर्थीचा अयं शब्दः अस्तु। तथैव प्र प्लस एषः, इट बिकम्स प्रैषः, अस्य अर्थः भवति प्रेरणा। तथा प्र प्लस एष्यः, अस्य अर्थः भवति प्रैष्यः, प्रेरणीयः, सेवकः इति अर्थद्वयं कर्तुं शक्यते। यह सदैव प्रेरणाम् इच्छति, प्रैष्यः इति वार्तिकम्। अधुना अग्रिमं वार्तिकं, यदि एतत् स्पष्टं चेत् अग्रिमं वार्तिकं प्रति गच्छामः। सरलं वर्तते खलु। अधुना तृतीयं वार्तिकं, ऋते च तृतीया समासे इति वार्तिकं। ऋते च तृतीया समासे, तस्य अर्थः कः इति चेत्, अवर्णात् यदि साक्षात् ऋत शब्द परे वर्तते, ऋते परे सति इति सप्तम्यन्त फॉर्म, ऋते परनिमित्तम् अस्ति ऋते, ऋत शब्द परे स्यात्। पूर्वनिमित्तं किम्? अवर्ण। कस्मिन् यदि तत्र पदं वर्तते, पदस्य अन्ते यदि अकारः वर्तते, ततः अनन्तरं ततः परं यदि ऋत शब्द वर्तते चेत् पूर्वपरयोः स्थाने एकः वृद्धि आदेशः स्यात् इति अर्थः। किन्तु कदा? यदि तत्र ऋत शब्द तृतीया समास संबंधी वर्तते, तृतीया तत्पुरुष समास, चेत् एव वक्तव्यं। तृतीया इति पदेन तैः तृतीया तत्पुरुष समासः स्वीक्रियते। उदाहरणं किम् इति चेत्, सुखेन ऋतः नाम सुखारतः इति तस्य अर्थः। सुखेन गतः इति अर्थः, ऋतः नाम गतः। अधुना सुखेन इति आकारान्तपदं वर्तते। तत्र यदा यदा समासः कर्तव्यः तदा तदा विभक्तिपदानां लोपः भविष्यति। तत्तु समासप्रकरणे वयं पठनं करिष्यामः एव। सुख प्लस ऋत इति अवशिष्यते, सुख प्लस ऋत इति अवशिष्यते। तत्र यदि संधि कर्तव्या चेत् आद्गुणः इति सूत्रं प्राप्नोति। आद्गुणसूत्र प्राप्ते सति अधुना अनेन वार्तिकेन तस्य किं क्रियते? इदं वार्तिकं तस्य अपवादं भवति। अधुना सुख प्लस ऋतः इति अवस्थायाम् अनेन वार्तिकेन वृद्धिः एकादेशः भवति। अकारस्य स्थाने तथा ऋकारस्य स्थाने एकः वृद्धिसंज्ञकवर्णः आनेतव्यः। वृद्धेषु आदेशत्रयाः भवन्ति, आ, ऐ, औ। आ इति आगच्छति, सः एकाकी नागच्छति। उरन् रपरः इति सूत्रतः येन रपरः सन् आर् इति प्रवर्तते, तेन सुखारतः
इति रूपं साध्यते। अधुना पुनः शङ्का तैः उत्पादिता। शङ्कामपि बोधयिष्यामि। तस्मात् प्राक् सुखेन ऋतः सुखार्थः इति लौकिकः विग्रहः, अयं तु लौकिकः विग्रहः। तत्र किं भवति, यदा यदा समासः कर्तव्यः तत्र विभक्तिपदानि यानि भवन्ति, प्रत्ययः विभक्तिप्रत्यये, यथा तृतीयविभक्तेः सु औजस् अम् औच्यस् टा टा इत्यस्य लोपः भविष्यति। ऋतः इति प्रथमा विभक्ति एकवचनं, तस्य प्रथमा विभक्तेः एकवचनस्य प्रत्ययः वर्तते सु इत्यस्यापि लोपः भविष्यति। केन इति चेत् सुपो धातु प्रातिपदिकयोः इत्यनेन सूत्रेण अवशिष्यते किं, सुख प्लस् ऋतः। अत्र किं प्राप्नोति, वस्तुतः अत्र अकारः वर्तते, तस्य अनन्तरं ऋकारः विद्यते, साक्षात् आद्गुणं प्राप्नोति। आद्गुणः प्राप्ते सति अनेन वार्तिकेन ऋते च तृतीयसमासे वृद्धिः भवति। वृद्धिः भवति नाम आ प्राप्नोति, आ केवलं आ न आगच्छति, उरन् रपरः इति साहाय्येन रपरस्सन् सः प्रवर्तते इति तस्य अर्थः। सुखार्थः इति रूपम् अनेन साध्यते। अधुना शङ्का, भवद्भिः तृतीया इति पदं वार्तिके किमर्थं योजितं? तत्र समासः तु भवेत्, समासे ऋते च समासे इति वक्तव्यं। तृतीया इति पदं किमर्थम् उपयुक्तम् इति तस्य प्रश्नः, पूर्वपक्षस्य प्रश्नः। प्रश्नः अवगतः? भवद्भिः यद् वार्तिकं तत्र लिखितम्, ओ वार्तिककारः, you have written a vartika like rate cha tritiya samase. Why are you adding tritiya padam in that vartikam? That is the question. Now, uttaram is paramaschasau ritah. This is karmadhare samas. This is not tritiya samas. Tritiya tatpurush samas. If I do not add the padam tritiya, then even in karmadhare samasa there is possibility of vriddhi. So I don't want to make vriddhi in karmadhare samas. That's why I am adding the padam tritiya. So if he do not wish to make vriddhi in karmadhare samasa, he need to add some padam. What is that padam? That is tritiya. So now what will happen? Parama plus ritah, this is the karmadhare samas. And here he doesn't want to make vriddhi. That's why he is adding a pada tritiya. By adding this pada tritiya, here vriddhi rekadesha will not happen. If vriddhi doesn't happen, then what is going to happen? Samanya sutrena sakshat gunadesha bhavishyati. Gunadesha api katham? अकारस्य स्थाने अकारः आनेतव्यः, सः एकाकी नागच्छति, उरन् रपरः इति साहाय्येन अर् इति भविष्यति चेत् परमर्थः इति तस्य रूपं भविष्यति। एतत् स्पष्टं? सरलम् एवमपि। अधुना अन्तिमं वार्तिकं प्रवत्सतर कम्बल वसन ऋण दशानां ऋणे। अधुना पश्यन्तु, प्रवत्सतर कम्बल वसन ऋण दशानां ऋणे इति वार्तिकं। ऋणे इति सप्तम्यन्तपदं। यदि ऋण शब्द परे वर्तते, ऋण शब्दात् प्राक् यदि either वत्सतर or कम्बल वसन ऋण or दश, if these words are there before ऋण शब्द, then what will happen? पूर्वपरयोः स्थाने वृद्धिरेकादेशः भवेत्। उदाहरणं किम्? एकम् उदाहरणम् अहं प्रदर्शयामि, तस्य आधारेण अन्यानि उदाहरणानि अवगन्तुं पारयन्ति भवन्तः। प्र इति शब्दः, प्र इति शब्दात् यदि ऋणं शब्द परे वर्तते, तत्र गुणादेशः न कर्तव्यः। अनेन वार्तिकेन तत्र किं भविष्यति? वृद्धिः भविष्यति इति तस्य अर्थः। उदाहरणं किं? प्र प्लस् ऋणम् अकारस्य तथा ऋकारस्य स्थाने आ इति वृद्धिरेकादेशो भवति। स उरन् रपरः इति साहाय्येन रपरस्सन् प्रवर्तते, आर् इति रूपं भविष्यति। प्रारणं नाम किम्? अधिकं ऋणम्। ऋण इत्यस्य अर्थः भवति डेप्त्, रैट्? अग्रिमम् उदाहरणं
वत्सतर प्लस ऋणम समानमेव वत्सतरार्णम। मीनिंग किम, अर्थः कः इति चेत् वत्साय वत्सस्य कृते यत् ऋणं स्वीक्रियते तदस्ति वत्सतरार्णम। तथैव कंबल ऋणम, कंबल यदि न भवति चेत् तस्य कृते अपि ऋणं कुर्वन्ति स्म जनाः, तत् कंबलार्णं वृद्धिरेखादेशः। कंबलस्य कृते ऋणम्, अर्थः तु सरलः। वसन प्लस ऋणं, कदाचित् वसनस्य कृते कर्तुं शक्यते ऋणं। वसन इत्यस्य अर्थः भवति वस्त्रं, वस्त्रस्य कृते ऋणं स्वीक्रियते स्म, वसनार्णं ऋणम्। अधुना ऋणं ऋणम् इट बिकम्स ऋणार्णम्। यदि कुतश्चित् ऋणं स्वीकृतं तस्य पुनः प्रत्यार्पणीयं भवति चेत् इतः स्वीकृत्य अपरस्मात् जनात् स्वीकृत्य एतस्य ऋणं यदि तत्र परतफेड करायची असेल तर एकाकडून घ्यायचं आणि दुसऱ्याला द्यायचं। एक ऋण फेडण्यासाठी दुसरं ऋण करणं त्याला म्हणायचं ऋणार्णम, है कि नहीं? ऐसे बहुत सारे लोग करते हैं, एक मित्र से लेकर के दूसरे मित्र का ऋण चुकवाते हैं। तो एक ऋण ये करने के लिए दूसरे मित्र से ऋण करना, उसको बोलते हैं ऋणार्णम। देश प्लस ऋणम, देश के लिए लिया गया हुआ ऋणम एवं वर्तते। अत्र वृद्धिः अपवादं कथं भवति तदस्माभिः पठितम्। अग्रिमं सूत्रं वर्तते उपसर्गः क्रियायोगे इत्यादिकं, तत्तु साक्षात् श्वः पश्यामः। अधुना यदि प्रश्नाः इत्यादिकं सन्ति एतस्मिन् विषये चेत् पृच्छन्तु, नो चेत् समापयामः। न प्रष्टव्यं किमपि? श्वः श्वः समीचीनम्। एक निमिषम, ऋणम का रुकर दोनों के स्थान पर बुद्धि संज्ञक वर्ण आ ऐ ओ ये 3 प्राप्त हुए। एतदर्थम आ ऐ ओ, आ ऐ औ एते प्राप्नुवन्ति, किन्तु तत्रापि आ आनेतव्यः उत ऐ आनेतव्यः उत औ आनेतव्यः, तत्तु स्थानेन्तरतमः इत्यनेन सूत्रेण अस्माभिः आनीयते। अत्र तु आ इत्यस्य एव अवकाशः वर्तते, अवसरः विद्यते, किन्तु सः एकाकी नागच्छति। ऋण अधिक ऋण इत्यस्मिन् शब्दे तत्र आ तु आगच्छति, सः एकाकी नागच्छति, सः सर्वदा रपरः सन् प्रवर्तते, उरण् रपरः इति साहाय्येन। यदि तत्र ऋणम् इति शब्दः वर्तते चेत् अल् आल् इति तत्र भवति, उरण् रपरः सर्वत्र प्रवर्तते इति तस्य अर्थः। अस्तु, धन्यवाद। पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरि ओम श्री गुरुभ्यो नमः। हरि ओम प्रणामाः। नमो नमः। मेलिशा नमो नमः, धन्यवादः। धन्यवाद। धन्यवाद महोदय।